श्रीगुरुभ्यो नमः। श्री वेदांतदेशिक विरचित दयाशतकस्थः द्वितीयश्लोकः। प्रथमश्लोके वेङ्कटगिरिं प्रणम्य द्वितीयश्लोकेन गुरुपरम्परां स्तौति कविः। पूर्वश्लोके दयादेवी इक्षुरसनदी स्रवन्ती रूपेण उपवर्णिता, किन्तु सा च स्रवन्ती घनीभूय वेङ्कटगिरिरभूत् इति तत्र कवेः कल्पना आसीत्। अत तत्र गिरौ स्नानं न शक्यते। स्नानाचरणाय जलरूपा नदी अपेक्षते। नद्यामपि सर्वत्र स्नानं न शक्यते। यत्र नद्याः वेगः न्यूनः, यत्र च जलावर्ताः न भवन्ति, तत्र सोपान अवतरणिकाः निर्मिताः भवन्ति, येन सर्वे प्रवाहवेगस्य आवर्तानां भयेन वा जले अवतीर्य सुलभतया तीर्थस्नानम् आचरितुं शक्नुयुः। तत्र श्लोके तादृशाः स्नानघट्टाः एव गुरुपरम्पराः इति अभिवर्णयति कविः। गुरुपरम्परा इत्युक्तत्वात् न केवलम् एकः गुरुः, अपि तु गुरूणां समूहः इव दयानद्याः घट्टाः विविधस्थानेषु वर्तन्ते इति तात्पर्यम्। आदौ श्लोकानुसन्धानम्। विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवासदयां बोधिपरिवाह परम्पराम्। विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवासदयां बोधिपरिवाह परम्पराम्। अत्र प्रयुक्तस्य तीर्थशब्दस्य साधुजनाः इत्यपि अर्थः वर्तते। यथा हि साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः, कालेन फलते तीर्थं सद्यः साधुसमागमः इत्यस्मिन् श्लोके तीर्थभूता हि साधवः इत्यत्र साधवः, महात्मानः, गुरुजनाः इत्यपि अर्थः सङ्गच्छते। तीर्थस्थानेषु नदीस्नानं नाम परमं पुण्यम्। कादम्बर्यां बाणभट्टः कथयति, गुरूपदेशो नाम पुरुषाणाम् अखिलमलप्रक्षालनक्षमम् अजलं स्नानम् इति। अस्तु, श्लोकं प्रति गच्छामः। पदविभागः। श्रीनिवास दयाम्बोधि परिवाह परम्परां तीर्थबहुलां शीतलां गुरुसन्ततिं विगाहे। विगाहे इति अत्र क्रियापदं। तन्नाम अवगाहनस्नानं करिष्ये इत्यर्थः। कुत्र विगाहे? श्रीनिवास दयाम्बोधि परिवाह परम्पराम्। श्रीनिवासस्य दया एव वाहिनी। तादृशवाहिनीनां परम्परा श्रेणी इत्यर्थः। पूर्वोत्पीडे तडागस्य परिवाह प्रतिक्रिया इति भवभूतिः उत्तररामचरिते धीरोदात्तस्य रामस्य दयाविषये वक्ति। परिवाहो नाम उत्प्रवाहः। यदा तडागे जलम् अधिकप्रमाणेन भवति तदा किञ्चित् छिद्रं कृत्वा जलस्य बहिर्गमनमार्गः कश्चन करणीयो भवति। अन्यथा च जलाधिक्येन जलबन्ध एव भिन्नो भवति। एवमेव हृदये यदा दुःखं, दया, करुणादि भावनाः अधिकप्रमाणेन भवन्ति तदा केनापि मार्गेण भावोद्गमः कल्पनीयः। तद्वदत्र भगवतः दया अनियन्त्रितया प्रवहति। तादृशसम्प्लुतोदके निर्मिताः परिवाहरूपाः एव अस्माकं गुरुपरम्पराः। कियत् सुन्दरम् उपमानमत्र इत्यवधेयम्। तीर्थबहुलां। तीर्थो नाम नदीपार्श्वे अवतरणसौलभ्याय निर्मिताः सोपान अवतरणिकाः। तादृशाः स्नानघट्टाः बहवः, यस्याः दया नाम नदेः। तादृशीं नदीं शीतलाम्, अवतरण अवगाहनयोग्यं सुखकरं जलमस्ति यस्यां शीतलजलम् इत्यर्थः। आदिभौतिक, आदिदैविक, आध्यात्मिक तापैः पीडितः जीवः अस्य तापत्रयशमनाय शीतलनदीस्नानं कर्तुं प्रयतते। गुरुसन्ततिम्। अत्र गुरुपरम्परा इत्येको अर्थः। गुरुः नाम सुमहान् अथवा बृहान् इत्यर्थः। सन्ततिः नाम संततिः
सम्यक् व्याप्तः प्रवाहः इत्यपि अन्यो अर्थः। एवमाहत्य तात्पर्यं श्रीनिवासदयानाम जलधेः प्रवाहाधिक्यनिवारणाय निर्मितेषु गुरुपरम्परानाम वाहिनीषु जला अवतरणिकासु यत्र च गुरुरूपस्नानघट्टाः समधिकाः सन्ति तत्र यस्यां च नद्यां जलं शीतलं सुखकरं तापनिवारकं च अस्ति तादृशगुरुपरम्परा नाम परिवाहपरम्परायां विगाहे अवगूह्य स्नानमाचरिष्ये इत्यर्थः। अयमेव पूर्वाचार्यवन्दनरूपस्य अस्य श्लोकस्य सारः। अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते। वन्दे वेदान्तदेशिकम्। विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवासदयां बोधिपरिवाहपरम्परा